चतुर्दशस्तवकः काली गौरी कुण्डलिनी च उपगीतवृत्तम्। कारणमखिलमतीनां मारणमन्तर्लसत्तमसः मन्दस्मितं महेश्वर सुदृशो मे श्रेयसे भवतु। विश्वतनुस्तनुगात्री वज्रमयी पुष्पसुकुमारी सर्वस्य शक्तिरबला काली गौर्यम्बिका जयति। तामहुर्जगदम्बां गौरीं केचित्परे कालीं सा गौरी महिलातनुरम्बरतनुरुच्यते काली। पाचकशक्ते काल्याः केवललिङ्गेन भिद्यते कालः यत्पाकतो गभीरात् भुवने सर्वेऽपि परिणामाः। सर्वभुवनाश्रयत्वा कालीनाम्नाधिगण्येन लोके तु व्यवहरणं विदुषां दिक्कालयोर्भाक्तं दिगदितिरगाद्यखण्डा परिणमयित्री स्मृता काली। दक्षस्यैका दुहिता साध्वी गुणभेदमुग्धदृशां देहे देहे सेयं कुण्डलिनी नाम जगदम्बा सा स्वपिति संसृतिमतां युञ्जानानां प्रबुद्धा स्यात्। मूलाधारादग्निर्ज्वलति शिरस्तशशि द्रवति कुण्डलिनी मयि मन्ये वीणाशयनात् प्रबुद्धेयम्। यद्द्रवति तत्र किं त्वं किं तत्र त्वमसि यज्ज्वलति किमु तत्रासि महेश्वरि यदु भयमेतद्विजानाति। एतावग्निशोमौ ज्वालभिश्चन्द्रकाभिरपि आवृणुतस्तनुमनयोर्व्यक्तित्वं मे पशुर्भवतु। अग्निस्त्वं सोमस्त्वं त्वमधो ज्वलसि द्रवस्योर्ध्वम् अमृतमनयोः फलं त्वं तस्य च भोक्त्री चिदम्बत्वं। किं नु सुकृतं मया कृतम् अखिलेश्वरि किं तपस्तप्तं क्रीडयसि मां प्रतिक्षणम् आनन्दसुधानिधावन्तः। शान्तं किं मम दुरितं शान्तं किं देवि ते स्वान्तम् अनुगृह्णासि विचित्रं मामप्यपराधीनां प्रथमम्। काली काली सन्ध्या रूपानुपासिता भवति विच्छिन्नस्मात्ताग्ने स्त्रेता कुत एव वह्निना। दातुं नार्जितमन्नं बहुदेव्येभ्यश्च भूतेभ्यः यत्किञ्चिदार्जितं वा कलत्रपुत्रान्वितोऽस्नामि। कश्चिदपि पापहारी न पुरश्चरितश्च ते मन्तः कं गुणमभिलक्ष्य मम प्रभुत्यसीन्तर्जगन्मातः। तव मयि पृथक्तनूजा प्रेमा चेत्पक्षपातोऽयम् अथवा सतां निसर्गः सोऽयं त्वयि चाम्ब सम्भाव्यः। लक्ष्यं विनैव मन्तः किं किं सिद्ध्यति कोटिशोऽप्युक्तः। दद्मश्च दधिलक्ष्यं तव रूपं गलति हा मन्त्रः। सङ्कल्पानां वाचाम् अनुभूतीनां च यन्मूलं यत्र प्राणोबद्धस्तल्लक्ष्यं देवि ते रूपं। नैसर्गिकस्ववृत्तेरहङ्कृतेर्मूलमन्विष्य तां किल साक्षात् कुरुते रमणमहर्षेरियं दृष्टिः। मन्ये पर्वतकन्ये मम सेयम् अहङ्कृतिर्महती अवतरतावर्षगणैरपि तन्मूलं न लब्धमहो। एष प्रौढो भगवति बहुलं गच्छत् अहङ्कारः। एतस्मिन्नै काले भवति चाबोधिकुण्डलिनी तव पश्चात् सम्भूतिं जानाति न सोऽयमद्यापि। प्रागिव गच्छति धीरं बिभेति मृत्योर्ननेदिष्टात् अतिपुष्टमहङ्कारं पशुमेतं तुभ्यमर्पयते। प्रमथपतिप्राणेश्वरि गणपतिरेकान्तभक्तोऽयम् उपगीतयो गणपतिरुपतिष्ठन्ता मिमाः प्रीत्या। उत्सवसहस्रलोलां कारवाच्यस्य गृहनाथाम्। इति श्रीभगवन्महर्षि रमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृतौ मासहस्रे चतुर्दशस्तवकः।